अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। वाणिज्योद्योगमन्त्री पीयूषगोयलः अद्य प्रभृतिः स्यात् स्विट्जर्लैण्ड् देशस्य द्विदिवसीय यात्रायां। वार्ताभिर्लभेत द्विपक्षीयार्थिक प्रतिभागितायै सुदृढत्वम्। सपादलस्य नेतारम् आज़म खान इत्येतं विरुद्ध्य आपत्तिपरे वक्तव्यपरे प्रकरणे अद्य रामपुरस्य विशिष्टन्यायालये अस्ति वादश्रवणम्। 19-द्विसहस्राब्दिके लोकसभानिर्वाचने प्रधानमन्त्री मुख्यमन्त्रिणौ अधिकारिणश्च विरुद्ध्य आपत्तिजनकटिप्पणीः विधातुम् अस्ति आरोपः। पेट्रोल डीजल इति तैलेन्धन विक्रये आवश्यकवस्त्वधिनियमः प्रवर्तितः। औद्योगिक व्यावसायिक उपयोगकर्तारः पेट्रोल पंप इत्यतः स्थानकेभ्यः इन्धनक्रयणं नैव कर्तुं शक्ष्यन्ति। पश्चिमैशिया क्षेत्रे शान्त्यै आबद्धाः सन्ति पुनरपि सम्भावनाः। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिना ट्रम्प इत्यमुना ईरान देशं विरुद्ध्य पुनराक्रमणानि अवरुद्धानि इति वक्तव्ये उक्तवान्। शान्तिसन्धिः अस्ति अन्तिमचरणे। अथेदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी जून मासस्य 13 दिनाङ्कतः 18 दिनाङ्कं यावत् फ्रांस स्लोवाकिया इत्येतयोः देशयोः यात्रायां स्यात्। यात्रावधौ प्रधानमन्त्री एवियन इति नगरे 52तमे G7 इति शिखरसम्मेलने प्रतिभागितां कुर्यात्। फ्रांस देशेन सह असौ रणनीतिकप्रतिभागितां नवीनां गतिं प्रदद्यात्। स्लोवाकिया इत्यत्र तेन देशेन सह प्रविधिव्यापारनिवेशक्षेत्रेषु सहयोगं दृढीकुर्यात्। विशेषतः वार्ता इयं वर्तते यत् अमुष्याः यात्रायाः लक्ष्यं रक्षासहयोगेन सह कृत्रिमबुद्धिमत्तायां स्वास्थ्यप्रविधौ स्टार्टअप्स इत्यत्र जायमानप्रौद्योगिकीषु स्यादिति। नीति आयोगस्य 11 शासी परिषदः उपवेशने प्रधानमन्त्री नरेन्द्र मोदी निरूपितवान् यत् अधिविश्वम् अनिश्चिततायाः अस्थिरतायाः कालः प्रवर्तते, परञ्च भारतम् आत्मविश्वासेन दृढसङ्कल्पेन च विकासपथि अग्रे प्रवर्तमानमस्ति। विकसितभारतस्य लक्ष्यं प्रति संवर्धमानस्य देशस्य पारस्परिककर्तव्यम् इतोपि संवर्धितम् अस्ति। तत्र प्रधानमन्त्री प्रोक्तवान् यत् भारतस्य जनसाङ्ख्यिकीय परं संवर्धनम् ऐतिहासिक अवसरो विद्यते। युवकेभ्यः गुणवत्तापूर्णशिक्षायाः उद्योगानाम् आवश्यकतानुगुणं कौशलविकासस्य अथ वृत्त्यवसरस्य उपलब्धता सर्वोच्च प्राथमिकता भवेत्। असौ अवोचत् यत् शक्ताः युवकाः एव विकसित भारतस्य यात्रायाः प्रमुखाः संवाहकाः भविष्यन्ति। एतेन साकमेव राज्यानां मध्ये सहयोगः, संवादः अथ अनुभवानां विनिमयं विकासस्य गतिः संवर्धयेत। महिलानां विषये असौ प्रतिपादितवान् यत् महिला नेतृत्वयुतः विकासः विकसित भारतस्य आधारशिला वर्तते। कृषि, नवाचार, विज्ञान क्षेत्राणि समेत्य विभिन्नक्षेत्रेषु नारीशक्तिः महत्त्वपूर्णं योगदानं करोति इति इत्येतत् सर्वं तेन सामाजिके सञ्चारपटले प्रकाशितम्। केन्द्रप्रशासनेन पेट्रोल डीजल इति तैलेन्धनस्य विक्रये आवश्यकवस्त्वधिनियमः प्रवर्तितः। एतस्य नियमस्य अनुसारम् औद्योगिकव्यावसायिकोपयोगकर्तारः पेट्रोल पंप इत्येतेभ्यः तैलस्थानकेभ्यः इन्धनक्रयणं नैव कर्तुं शक्ष्यन्ति। केन्द्रीय मंत्री अश्विनी वैष्णवः गुरुवासरे जयपुरस्थितस्य मालवीय नेशनल इंस्टीट्यूट ऑफ टेक्नोलॉजी इत्येतस्य भ्रमणं कृतवान्। असौ तत्र प्राध्यापकैः अथ छात्रैः साकं संवादम् अपि साधितवान्। अत्रावधौ असौ क्वांटम कंप्यूटिंग एंड सेमीकंडक्टर इत्येतस्यां प्रौद्योगिक्याम् आयोजिते प्रश्नोत्तरपरे सत्रे अपि प्रतिभागितां स्वीकृतवान्। तत्रासौ समुद्घोषितवान् यत् MNIT इत्यत्र क्वांटम इति प्रयोगशाला
अथ AI इति परिसरगता प्रयोगशाला स्थापिते भवेताम् इति। विदेशमन्त्री डॉक्टर एस जयशंकरः बुल्गारिया फिनलैंड इत्येतयोः देशयोः आधिकारिकयात्रायां वर्तते। एतस्मिन् सम्बन्धे असौ सूचनां प्रकाशयन् सामाजिके सञ्चारपटले एक्स इत्यत्र लिखितवान् यत् हेलसिंकी इत्यत्र फिनलैंड देशस्य विदेशमन्त्री पदासीनाम् एलिना वाल्टोनेन् इत्येतां सम्मिल्य प्रसन्नताम् अनुभवामि। आवाभ्याम् आङ्किकीकरणे सततविकासकरणे रणनीतिकसहभागिता सम्बन्धायाः प्रगतेः समीक्षा कृता। सममेव आवाभ्याम् ऊर्जान्तरिक्षादिषु अन्येषु अपि क्षेत्रेषु सहयोगं समुद्दिश्य चर्चा विहिता। अत्रान्तरे स्वीय राजनीतिकसम्बन्धानां गतिम् अभिलक्ष्य व्यापारनिवेशसमेधने अपि सहमतिः प्रकटितं गता। युव संगमस्य षष्ठ संस्करणस्य अंतर्गतं छत्तीसगढ़ राज्यतः समागतं युवा प्रतिनिधिमण्डलं केन्द्रीय शिक्षा मंत्रिणा धर्मेन्द्र प्रधानेन समं मिलितवत्। देहली स्थितस्य भारतीय प्रौद्योगिकी संस्थानस्य नेतृत्वे देहलीं प्राप्तेन एतैः युवा प्रतिनिधिभिः समं धर्मेन्द्र प्रधानः संवादं समाचर्य तदीयान् अनुभवान् परामर्शान् च श्रुतवान्। अत्रान्तरे धर्मेन्द्र प्रधानः यूनः कथितवान् यत् ते देशस्य विकासयात्रायां सक्रिय सहभागितां समाचरन्तु। असौ उक्तवान् यत् युवा संगम कार्यक्रमः देशस्य विविध संस्कृतेः भाषाणां परम्पराणां च अवबोधनार्थम् एकः महत्वपूर्णः माध्यमः अस्ति यद्धि राष्ट्रीयैकताम् इतोपि सुदृढ़ां करोति। माननीय प्रधानमंत्री नरेंद्र मोदी जी की कल्पना है, देश की युवाओं के अंदर बहुत शक्ति है। उनका विश्वास है भारत के युवाओं को अवसर देने में वो कुछ भी कर सकते हैं, नई ऊंचाई तक पहुंच सकते हैं। इसी को साकार करने के लिए, एक भारत श्रेष्ठ भारत को प्रतिपादित करने के लिए उनकी कल्पना से भारत सरकार की शिक्षा विभाग युवा संगम कार्यक्रम आयोजन कर रहा है। मैं आज इस प्रकार की 50 बच्चों को मिलकर मेरा विश्वास को दोहराता हूँ, हमारी देश की नई पीढ़ी विश्व की समस्या का समाधान निकाल के ही रहेगा। नवदेहली स्थिते इंडिया हैबिटेट सेंटर इत्यत्र आयोजितायाः एकल कला प्रदर्शन्याः वञ्चना एकवृत्तान्त इत्येतस्याः शुभारम्भः केन्द्रीय संस्कृत पर्यटन मंत्री गजेन्द्र सिंह शेखावतः कृतवान्। आशिमामे मोहौरात्रायाः एतस्यां प्रदर्शन्यां समाजस्य विभिन्न वर्णानि मानवीय संवेदनाः अथ जीवनस्य संघर्षाः कलाकृतिमाध्यमेन प्रस्तुतं गताः। सेवा की प्रशासनिक अधिकारी आदरणीय आशिमा जी के जीवन का दूसरा पक्ष, एक सफल ब्यूरोक्रेट होने के साथ में अपने भावों की अभिव्यक्ति को विभिन्न माध्यमों के साथ में संप्रेषित करना, और जब किसी कलाकार की कला में इतनी विविधता हो तब ये उस कलाकार की कला के प्रति और भावनाओं की गहराई जो उसके जीवन में, उसके दिल में है, जिनको वो अभिव्यक्त करना चाहते हैं, जीवन के अनकहे शब्दों को जिस तरह से उन्होंने उस वंचना को एक खूबसूरती के साथ में अभिव्यक्त किया है, मैं उनको बहुत सारी शुभकामनाएं देता हूँ। मेरा एक मेन जो आज इसका इस वंचना जो ये पेंटिंग एग्जीबिशन है उसमें मेन मेरा यही वो था कि मैं उस तरफ उस जो अपने अंदर हम लोग एब्सेंस और लॉन्गिंग को लेके लोनली फील ना करें, बट अपने साथ वालों के साथ जुड़ें और उनको वो सपोर्ट दें जिससे कि वो पूर्ण हो। वाणिज्योद्योग मंत्री पीयूष गोयलः अद्य प्रभृति स्विट्जरलैंड देशं गच्छति। अत्रान्तरे असौ स्विट्जरलैंड देशस्य राष्ट्रपतिना आर्थिक प्रकरणानां राज्यसचिवेन च समं संवादं करिष्यति। पीयूष गोयलस्तत्र स्विस् इति औषधोद्योग सम्बद्धैः प्रमुखैः प्रतिनिधिभिः सममपि संवादं करिष्यति। वाणिज्योद्योग मन्त्रालयेन कथितं यदेषा यात्रा देशयोर्मध्यगताम् आर्थिक सहभागिताम् अतोपि सुदृढां करिष्यति। बिहार विधानसभा परिषदः 10 आसनेषु समाचरितानां द्वैवार्षिकनिर्वाचनानाम् अथ उपनिर्वाचनानां परिणामाः घोषितं गताः। एतस्मिन् निर्वाचने सर्वे एव 10 प्रत्याशिनः निर्विरोधं जयं प्राप्तवन्तः। एतदनु राष्ट्रीय जनतांत्रिक संयुतेः 9 अथ राष्ट्रीय जनता
राष्ट्रीय जनता दलस्य एकः प्रत्याशी विजयं समर्जितवन्तः। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणः विगतदिने अन्तर्जालमाध्यमेन ग्लोबल कन्वर्जेन्स फॉर ग्रोथ समिट इत्याख्ये शिखरसम्मेलने सहभागितां कृतवती। वित्तमन्त्रालयस्य अनुसारम् एतस्य शिखरसम्मेलनस्य उद्देश्यं विकसितोदीयमानानाम् अर्थव्यवस्थानां नेतॄणाम् एकस्मिन् मञ्चे समानयनमासीत्। सहैव प्रभावी वैश्विकाधारभूतसंरचनायाः अन्तर्गतं सन्तुलितार्थिकविकाससंवर्धनपरेषु उपायेषु चर्चा अपि एतस्य सम्मेलनस्य उद्देश्यभूता आसीत्। एतस्य शिखरसम्मेलनस्य अध्यक्षतां फ्रांस् देशस्य राष्ट्रपतिः इमैनुएल मैक्रों इत्येषः कृतवान्। समाजवादी पार्टी इत्येतस्य दलस्य नेतुः आजम खान इत्येतस्य विरोधे आपत्तिपरे प्रकरणे अद्य वादश्रवणं समाचर्येत। एतत् प्रकरणं 7 वर्षपूर्वं समाचरितेन लोकसभानिर्वाचनेन सम्बद्धं, यत्र तदानीं काले आजम खानः समाजवादी पार्टी इत्येतस्य अथ कांग्रेस संयुतेः प्रत्याशित्वेन निर्वाचनं च स्पर्धेत् स्म। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः सूचितवान् अस्ति यत् ईरान देशस्य नेतृभिः समं संवादं समाचर्य असौ ईरान देशमालक्ष्य निर्धारिताक्रमणानि निरस्तीकृतवान् अस्ति। एतस्मिन् विषये तेन उक्तं यत् सामाजिके ईरान देशस्य नेतृत्वस्य स्वीकृतिं सम्प्राप्य अहं संयुक्तराष्ट्र अमेरिका देशस्य राष्ट्रपतित्वेन ईरान देशम् आलक्ष्य निर्धारितानि आक्रमणानि निरस्तीकृतवान् अस्मि। भारत अफगानिस्तान दलयोर्मध्ये जून मासस्य 13 दिनाङ्कतः आरभ्यते स्पर्धात्रयस्य एकदिवसीय क्रिकेट श्रृङ्खला प्रतियोगिता। प्रतियोगितायाः प्रथमां स्मर्तां जमाश्रित्य क्रिकेट क्रीडाप्रेमिषु समुत्साहः वर्धमानः। भारतीय दलस्य धर्मशालां प्रापणात् परम् अधुना अफगानिस्तान दलम् अपि काङ्गड़ा विमानपत्तनं प्राप्तम्। ऐषमः फीफा पादकन्दुक विश्वचषक प्रतियोगिता समारब्धा। प्रतियोगितायाः शुभारम्भः मेक्सिको नगरस्य प्राङ्गणे उद्घाटनकार्यक्रमैः अभवत्। तत्र हि शकीरा, बर्नाबाय, जे बेल्विन् प्रभृतिभिर्प्रसिद्धैः स्वप्रस्तुतयः प्रदत्ताः। कार्यक्रमः प्रायः 90 कलात्मकम् अभवत्। तत्र सह नेतृत्वमतः मेक्सिको इति दलस्य दक्षिणाफ्रीका इति दलस्य च मध्ये अभवत्। प्रथमा स्पर्धा मेक्सिको दलेन च विजयः समर्जितः। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावद् मङ्गलं भूयात्।